अथ 10मः सर्गः। तत्र दिव्योपमम् मुख्यम् स्फाटिकम् रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनम् दान्तकाञ्चन चित्राङ्गैर्वैदूर्यैश्च वरासनैः महार्हास्तरणोपेतैरुपपन्नम् महाधनैः तस्य चैकतमे देशे दिव्यमाल्योपशोभितम् ददर्श पाण्डुरम् छत्रम् ताराधिपतिसन्निभम् जातरूपपरिक्षिप्तम् चित्रभानोः समप्रभम् अशोकमाला विततम् ददर्श परमासनम् वालव्यजनहस्ताभिर्वीज्यमानम् समम् ततः गन्धैश्च विविधैर्जुष्टम् वरधूपेन धूपितम् परमास्तरणास्तीर्णमाविकाजिनसंवृतम् दामभिर्वरमाल्यानाम् समन्तादुपशोभितम् तस्मिन् जीमूतसङ्काशम् प्रदीप्तोज्ज्वलकुण्डलम् लोहिताक्षम् महाबाहुम् महारजतवाससम् लोहितेनानुलिप्ताङ्गम् चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदम् सतडिद्गुणम् मृतमाभरणैर्दिव्यैः सुरूपम् कामरूपिणम् सवृक्षवनगुल्माढ्यम् प्रसुप्तमिव मन्दरम् क्रीडित्वोपरतम् रात्रौ वराभरणभूषितम् प्रियम् राक्षसकन्यानाम् राक्षसानाम् सुखावहम् पीत्वाप्युपरतम् चापि ददर्श स महाकपिः भास्वरे शयने वीरम् प्रसुप्तम् राक्षसाधिपम् निःश्वसन्तम् यथा नागम् रावणम् वानरोत्तमः आसाद्य परमोद्विग्नः सोपासर्पत्सुभीतवत् अथारोहणमासाद्य वेदिकान्तरमाश्रितः क्षीबम् राक्षसशार्दूलम् प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतः शयनम् शुभम् गन्धहस्तिनि संविष्टे यथा प्रस्रवणम् महत् काञ्चनाङ्गदसन्नद्धौ ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावतविषाणाग्रैरापीडनकृतव्रणौ वज्रोल्लिखितपीनांसौ विष्णुचक्रपरीक्षतौ पीनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणनखाङ्गुष्ठौ स्वङ्गुलीयकलक्षितौ संहतौ परिघाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षाविवोरगौ शशक्षतजकल्पेन सुशीतेन सुगन्धिना चन्दनेन परार्ध्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्वदेवदानवराविणौ ददर्श स कपिस्तस्य बाहूशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ताभ्याम् सपरिपूर्णाभ्यामुभाभ्याम् राक्षसेश्वरः शुशुभे चलसङ्काशशृङ्गाभ्यामिव मन्दरः चूतपुन्नागसुरभिर्बकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धपुरःसरः तस्य राक्षसराजस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् मुक्तामणिविचित्रेण काञ्चनेन विराजिता मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम् रक्तचन्दनदिग्धेन तथा हारेण शोभिना पीनायतविशालेन वक्षसाभिविराजिता पाण्डुरेणापविध्येन क्षौमेण क्षतजे क्षणम् महार्हेण सुसंवीतम् पीतेनोत्तरवाससा माशराशिप्रतीकाशम् निःश्वसन्तम् भुजङ्गवत् गाङ्गे महति तोयान्ते प्रसुप्तमिव कुञ्जरम् चतुर्भिः काञ्चनैर्दीपैर्दीप्यमानम् चतुर्दिशम् प्रकाशीकृतसर्वाङ्गम् मेघम् विद्युद्गणैरिव पादमूलगताश्चापि ददर्श सुमहात्मनः पत्नीः सप्रियभार्यस्य तस्य रक्षः पतेर्गृहे शशिप्रकाशवदना वरकुण्डलभूषणाः
अम्लानमाल्याभरणा ददर्श हरियूथपः नृत्यवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः वराभरणधारिण्यो निषण्णा ददृशे कपिः वज्रवैदूर्यगर्भाणि श्रवणान्तेषु योषिता ददर्शतापनीयानि कुण्डलान्यङ्गदानि च तासाम् चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरराजविमानम् तन्नभस्तारागणैरिव मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः तेषु तेष्वकाशेषु प्रसुप्तास्तनुमध्यमाः अङ्गहारैस्तथैवान्या कोमलैर्नृत्यशालिनी विन्यस्तशुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी काचिद्वीणाम् परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनीपोतमाश्रिता अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला पटहम् चारु सर्वाङ्गीन्यस्य शेते शुभस्तनी चिरस्य रमणम् लब्ध्वा परिष्वज्येव कामिनी काचिद्वीणाम् परिष्वज्य सुप्ता कमललोचना वरम् प्रियतमम् गृह्य सकामेव हि कामिनी विपञ्चीम् परिगृह्यान्या नियता नृत्यशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी अन्या कनकसङ्काशैर्मृदुपीनैर्मनोरमैः मृदङ्गम् परिविध्याङ्गैः प्रसुप्ता मत्तलोचना भुजपाशान्तरस्थेन कक्षगेन कृशोदरी पणवेन सहानिन्द्या सुप्ता मदकृतश्रमा डिण्डिमम् परिगृह्यान्या तथैवासक्तडिण्डिमा प्रसुप्ता तरुणम् वत्समुपगृह्येव भामिनी काचिदाडम्बरम् नारी भुजसम्भोगपीडितम् कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशीमपविध्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबला मालेव परिमार्जिता पाणिभ्याम् च कुचौ काचित् सुवर्णकलशोपमौ उपगुह्या बला सुप्ता निद्रा बलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्यशुश्रोणीम् प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि परिष्वज्य वरस्त्रियः निपीड्य च कुचैः सुप्ताः कामिन्यः कामुकानिव तासामेकान्तविन्यस्ते शयानाम् शयने शुभे ददर्शरूपसम्पन्नामथ ताम् स कपिस्त्रियम् मुक्तामणिसमायुक्तैर्भूषणैः सुविभूषिता विभूषयन्तीमिव च स्वश्रिया भवनोत्तमम् गौरीम् कनकवर्णाभामिष्टामन्तःपुरेश्वरीम् कपिर्मन्दोदरीम् तत्र शयानाम् चारुरूपिणीम् सताम् दृष्ट्वा महाबाहुर्भूषिताम् मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननन्दहरियूथपः आस्फोटयामास चुचुम्बपुच्छम् ननन्दचक्रीडजगौ जगामा स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वाम् प्रकृतिम् कपीनाम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 10मः सर्गः।